वातूलनामा सीमातीतात्मभूमा मम हयवदना देवता दर्विदारिः याता श्वेताब्जमध्यं प्रविमलकमलस्रद्धरा दुग्धराशिः स्मेरा सा राजराजप्रभृतिनुतपदा सम्पदं संविधत्ता। तारा ताराधिनाथ स्फटिकमणि सुधा हीरहाराभिरामा रामा रत्नाब्धिधन्या कुशलिकुच परिरम्भ संरम्भधन्या माद्यानन्यार्हदास्य प्रणत तदिपरित्राण सत्रात्तदीक्षा दक्षा साक्षात् कृतैषा सपदि हयमुखी देवता सावतान्नः। अन्तर्ध्वान्तकल्पं निगमहृता सुरध्वंसनैकान्तकल्पं कल्याणानां गुणानां जलधिम् अभिननमद्बान्धवं सैन्धवास्यं शुभ्रां शुभ्राजमानं दधतमरिदरे पुस्तकं हस्तकञ्जैः भद्रां व्याख्यानमुद्रामपि हृदि शरणं यामतारं सदारम्। वन्दे तं देवमाद्यं नमदमरमहारत्नकोटीरकोटि वाटी निर्यत्न निर्यद्घृणिगणमसृणीभूत पादांशुजातं श्रीमद्रामानुजार्य श्रुतिशिखर गुरुब्रह्मतन्त्रस्वतन्त्रैः पूज्यं प्राज्यं सभाज्यं कलिरिपु गुरुभिः शश्वदश्वोत्तमाङ्गम्। विद्या हृद्यानवद्या यदनघ करुणासारप्रसारप्रसादा धीरा धारा धरायामजनि जनिमतां तापनिर्वापयित्री श्रीकृष्णब्रह्मतन्त्रादिमपदकलिजित् संयमीन्द्रार्चितं तद् श्रीमद्धामादिभूप प्रथयतु कुशलं श्रीहयग्रीवनाम। ज्ञानानन्दामलात्मा कलिकलुषमहातूलवातूलनामा सीमातीतात्मभूमा मम हयवदना देवता दर्विदारिः याता श्वेताब्जमध्यं प्रविमलकमलस्रद्धरा दुग्धराशिः स्मेरा सा राजराजप्रभृतिनुतपदा सम्पदं संविधत्ता। तारा ताराधिनाथ स्फटिकमणि सुधा हीरहाराभिरामा रामा रत्नाब्धिधन्या कुशलिकुच परिरम्भ संरम्भधन्या माद्यानन्यार्हदास्य प्रणत तदिपरित्राण सत्रात्तदीक्षा दक्षा साक्षात् कृतैषा सपदि हयमुखी देवता सावतान्नः। अन्तर्ध्वान्तकल्पं निगमहृता सुरध्वंसनैकान्तकल्पं कल्याणानां गुणानां जलधिम् अभिननमद्बान्धवं सैन्धवास्यं शुभ्रां शुभ्राजमानं दधतमरिदरे पुस्तकं हस्तकञ्जैः भद्रां व्याख्यानमुद्रामपि हृदि शरणं यामतारं सदारम्। वन्दे तं देवमाद्यं नमदमरमहारत्नकोटीरकोटि वाटी निर्यत्न निर्यद्घृणिगणमसृणीभूत पादांशुजातं श्रीमद्रामानुजार्य श्रुतिशिखर गुरुब्रह्मतन्त्रस्वतन्त्रैः पूज्यं प्राज्यं सभाज्यं कलिरिपु गुरुभिः शश्वदश्वोत्तमाङ्गम्। विद्या हृद्यानवद्या यदनघ करुणासारप्रसारप्रसादा धीरा धारा धरायामजनि जनिमतां तापनिर्वापयित्री श्रीकृष्णब्रह्मतन्त्रादिमपदकलिजित्। संयमीन्द्रार्चितं तद्। श्रीमद्धामादिभूप प्रथयतु कुशलं श्रीहयग्रीवनाम। ज्ञानानन्दामलात्मा कलिकलुषमहातूलवातूलनामा सीमातीतात्मभूमा मम हयवदना देवता दर्विदारिः याता श्वेताब्जमध्यं प्रविमलकमलस्रग्धरा दुग्धराशिः स्मेरा सा राजराजप्रभृतिनुतपदा सम्पदं संविधत्ता। तारा ताराधिनाथ स्फटिकमणि सुधाहीरहाराभिरामा रामा रत्नाब्धिधन्या कुशलिकुच परिरम्भ संरम्भधन्या माद्यानन्यार्हदास्य प्रणत तदिपरित्राणसत्रात्तदीक्षा दक्षा साक्षात् कृतैषा सपदि हयमुखी देवता सावतान्नः। अन्तर्ध्वान्तकल्पं निगमहृता सुरध्वंसनैकान्तकल्पं कल्याणानां गुणानां जलधिम् अभिननमद्बान्धवं सैन्धवास्यं शुभ्रां शुभ्राजमानं दधतमरिदरे पुस्तकं हस्तकञ्जैः भद्रां व्याख्यानमुद्रामपि हृदि शरणं यामतारं सदारम्। वन्दे तं देवमाद्यं नमदमरमहारत्नकोटीरकोटि वाटी निर्यत्न निर्यद्घृणिगणमसृणीभूत पादांशुजातं श्रीमद्रामानुजार्य श्रुतिशिखर गुरुब्रह्मतन्त्रस्वतन्त्रैः पूज्यं प्राज्यं सभाज्यं कलिरिपु गुरुभिः शश्वदश्वोत्तमाङ्गम्। विद्या हृद्यानवद्या यदनघ करुणासारप्रसारप्रसादा धीराधारा धरायामजनि जनिमतां तापनिर्वापयित्री श्रीकृष्णब्रह्मतन्त्रादिमपदकलिजित् संयमीन्द्रार्चितं तद्। श्रीमद्धामादिभूप प्रथयतु कुशलं श्रीहयग्रीवनाम। ज्ञानानन्दामलात्मा कलिकलुषमहातूलवातूलनामा सीमातीतात्मभूमा मम हयवदना देवता दर्विदारिः याता श्वेताब्जमध्यं प्रविमलकमलस्रग्धरा दुग्धराशिः स्मेरा सा राजराजप्रभृतिनुतपदा सम्पदं संविधत्ता। तारा ताराधिनाथ स्फटिकमणि सुधाहीरहाराभिरामा रामा रत्नाब्धिधन्या कुशलिकुच परिरम्भ संरम्भधन्या माद्यानन्यार्हदास्य प्रणत तदिपरित्राणसत्रात्तदीक्षा दक्षा साक्षात् कृतैषा सपदि हयमुखी देवता सावतान्नः। अन्तर्ध्वान्तकल्पं निगमहृता सुरध्वंसनैकान्तकल्पं कल्याणानां गुणानां जलधिम् अभिननमद्बान्धवं सैन्धवास्यं शुभ्रां शुभ्राजमानं दधतमरिदरे पुस्तकं हस्तकञ्जैः भद्रां व्याख्यानमुद्रामपि हृदि शरणं यामतारं सदारम्। वन्दे तं देवमाद्यं नमदमरमहारत्नकोटीरकोटि वाटी निर्यत्न निर्यद्घृणिगणमसृणीभूत पादांशुजातं श्रीमद्रामानुजार्य श्रुतिशिखर गुरुब्रह्मतन्त्रस्वतन्त्रैः पूज्यं प्राज्यं सभाज्यं कलिरिपु गुरुभिः शश्वदश्वोत्तमाङ्गम्। विद्याहृद्यानवद्या यदनघ करुणासारप्रसारप्रसादा धीराधारा धरायामजनि जनिमतां तापनिर्वापयित्री श्रीकृष्णब्रह्मतन्त्रादिमपदकलिजित् संयमीन्द्रार्चितं तद् श्रीमद्धामादिभूप प्रथयतु कुशलं श्रीहयग्रीवनाम। ज्ञानानन्दामलात्मा कलिकलुषमहातूलवातूलनामा सीमातीतात्मभूमा मम हयवदना देवता दर्विदारिः याता श्वेताब्जमध्यं प्रविमलकमलस्रग्धरा दुग्धराशिः स्मेरा सा राजराजप्रभृतिनुतपदा सम्पदं संविधत्ताम्। तारा ताराधिनाथ स्फटिकमणि सुधाहीरहाराभिरामा रामा रत्नाब्धिधन्या कुशलिकुच परिरम्भ संरम्भधन्या माद्यानन्यार्हदास्य प्रणत तदिपरित्राणसत्रात्तदीक्षा दक्षा साक्षात् कृतैषा सपदि हयमुखी देवता सावतान्नः। अन्तर्ध्वान्तकल्पं निगमहृता सुरध्वंसनैकान्तकल्पं कल्याणानां गुणानां जलधिम् अभिननमद्बान्धवं सैन्धवास्यं शुभ्रां शुभ्राजमानं दधतमरिदरे पुस्तकं हस्तकञ्जैः भद्रां व्याख्यानमुद्रामपि हृदि शरणं यामतारं सदारम्। वन्दे तं देवमाद्यं नमदमरमहारत्नकोटीरकोटि वाटी निर्यत्न निर्यद्घृणिगणमसृणीभूत पादांशुजातं श्रीमद्रामानुजार्य श्रुतिशिखर गुरुब्रह्मतन्त्रस्वतन्त्रैः पूज्यं प्राज्यं सभाज्यं कलिरिपु गुरुभिः शश्वदश्वोत्तमाङ्गम्। विद्याहृद्यानवद्या यदनघ करुणासारप्रसारप्रसादा धीराधारा धरायामजनि जनिमतां तापनिर्वापयित्री श्रीकृष्णब्रह्मतन्त्रादिमपदकलिजित् संयमीन्द्रार्चितं तद् श्रीमद्धामादिभूप प्रथयतु कुशलं श्रीहयग्रीवनाम।